नरोय सर्गादर्कः सर्गः भवति विसर्गः Realmente अर्कः आई नरोय मोहित मिश्रा प्राप्त अहम द्विवेदी रामताय द्विवेदी अच्छा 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 अत्र पटलं मोहित मिश्रा इत्यस्य प्रति तेन युज्यते सृशोवा सर्गादर्कः क्षतो युगमियुतं शान्तकं चन्द्रबिम्बं श्रीबाहु शक्रमेदो हरिशयनहकाराः मनुश्रीकराख्यः ये श्रीकर मंत्र भवति सर्गादर्कः क्षतः विंशतियुग्मम् ईयुतम् अर्थात ओ सर्गात् विसर्गात् तत्र विसर्गः अकारादिवर्णानाम् अन्तिमः भवति विसर्गः स्वराणाम् अन्तिमः विसर्गः और ककारः भवति आदिमः तो अकार अहकारम् आरभ्य द्वाविंशवर्णः उ अन्तिम अक्षरः क्षकारः विपरीतक्रमेण अर्थात विसर्गम् आरभ्य अह अम औम औम ऐम ऐम लिरिंग लिरिंग ग्रीं ग्रीं इत्यादि तत्र द्वादशमः भवति उकारः और अक्षरः अर्थात क्षकर क्षकार क्ष अक्षरः विपरीतक्रमेण विंशतितमः भवति स एव ई युक्तः ति अर्थात शान्तबिम्बं तिकारः तकारः द्वित्व तकारद्वयम् अर्थात ति उ पश्चात ति उत्ति तकारद्वयम् ति चंद्रबिंबम षकारः सर्गादर्गक्षतो विंशतियुगमियुतं शान्तकं शान्तकं षकारः शान्तकं चंद्रबिंबम चंद्रबिंब भवति ठकारः तो अर्थात षकारोत्तरवर्ती ठकार इति अस्य द्वितीय अस्य उत्तिष्ठ इति पदं निष्पद्यते श्रीबाहु अर्थात बाहु नाम हस्तम श्रीबाहु अर्थात श्रीकरः तत्र श्रीकरः श्रीय करणार्थ धातु अपि भवति आख्यात इति पक्षे करः करं हस्तं भवति श्रीबाहु श्रीकरः उत्तिष्ठ श्रीकर तदनन्तरं शुक्रवर्णः सकारः मेदोवर्णः वकारः हरिशयन शेष नागवर्णः आ अनंतवर्णः आ स्वा और सर्वान्ते हा अर्थात स्वाहा वन्यजाया मंत्रः निष्पद्यते तो उस मंत्र अष्टाक्षर मंत्रः भविष्यति उत्तिष्ठ श्रीकर स्वाहा ये उत्तिष्ठ श्रीकर स्वाहा इत्यस्य मंत्रस्य ये सप्तशत्या प्रथमे चरित्रे भवति बोधं च नियताम् अस्य नियताम् अच्युतो लघु किं वर्तते सात्वमित्थं प्रभावैश्वैर्दारे देवी संस्था मोहे दौदरादर्शौ असरौ मधुपेट शेषशयानः भगवन्तं नारायणं योगनिद्रायां विलीनं भगवन्तं नारायणम् उत्थापयित मधुकैटभः मधुकैटभ मधुकैटभाभ्यां भीतः कृष्णः भगवान् धाता ब्रह्मा एतान् भगवन्तं प्रार्थयते तो तत्र उत्तिष्ठ श्रीकर एवं मंत्रः अनेन मंत्रेण उत्तिष्ठ श्रीकर स्वाहा अनेन मंत्रेण भगवतः योगनिद्रातः व्युत्थानं भवति और व्युत्थितस्य तद्भवति सज्जनावन खलनिग्रहादि व्यापारे प्रवृत्तिः अस्य वामदेवः ऋषिः पंक्तिश्छन्दः और हरिः अंगानि यान्ते हुमन्ते यकारादिभिः अस्य कराङ्गन्यासः तत्र वामदेवर्षये नमः शिरसि पंक्तिश्छन्दसे मुखे हरिदेवतायै हृदये श्रीं बीजाय गुह्ये स्वाहा शक्तये पादयोः तो भीषय भीषय हुम त्रासय त्रासय हुम शिरसि मर्दय मर्दय शिखा प्रध्वंसय प्रध्वंसय कवचाय हुम रक्ष रक्ष अस्त्राय फट् इति तत्र आगमिकत्वात् एवं कथं भवति इति न ऊहनीयम् आगम वचनं प्रमाणीकृत्वा एवमेव ऋषियादि अन्यासः क्रियते तत्र संकेतं वर्तते भीषत्रासप्रमरदप्रसहित
गरिर्ध्वंस संरक्षैर्द्विरुक्तैः द्विरुक्ते एकैकं भीषय भीषय तत्र भीषय भीषय त्रासय त्रासय मर्दय मर्दय इत्यादि भी ध्वंसय ध्वंसय और द्विरुक्तैः मूर्धा हृदय शिरा शिखा कवच नेत्र अस्त्रादि न्यासं कुर्यात् मूर्धाक्षिकण्ठ हृदयोदरसोरुजानो पादद्वयेषु लिपिषो न्यसन्तु स्वदेहे विप्रादिकान् मुखोरुपरेषु वर्णा शक्रादिकानपि करेषु ततस्तदस्रान् श्रीकरमन्त्रस्य अष्टाक्षराणां न्यासः शिरसि नेत्रद्वये कण्ठे हृदये उदरे उरुद्वये जानुद्वये पादद्वये तत्र मूर्धा नेत्रद्वये कण्ठ हृदय उदर उरुद्वये जानुद्वये पादद्वये अष्टस्थानेषु तत्र एवं भविष्यति ओम इति शिरसि श्री इति उत् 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 उ इति मुखे उदि नेत्रद्वये ति इति कण्ठे तिष्ठ इति हृदये श्री उदरे का उरुद्वये रा इति जानुद्वये स्वाहा इति पादद्वये तो एवं यद्वा ओम मूर्धनि तिम नेत्रयोः ष्ठं कण्ठे श्रीं हृदये कम उदरे रंग उर्वो स्वाम जानौ हाम पादयो एवं तद्वद् ब्राह्मणादिभ्यो ब्राह्मणोभ्यो मुखे क्षत्रियेभ्यः पावो और वैश्येभ्यः उरौ शूद्रेभ्यः पादयो तद्वद् करन्यासः चक्रा शंख चक्रगदापदम कम चक्राय रंग शंखाय स्वाम गदायै हाम पदमाय अनेन ऊर्ध्वदक्षबाहु अधो दक्षबाहु स्वाम ऊर्ध्व वामबाहु अधः वामबाहु एवं आयुधानामपि न्यासः क्रियते अत्र ध्यानं कीदृशं दुग्धाब्धिदीप पठ्यतां दुग्धादिद्वीप वरीय प्रविलसत सुरोद्यानकल्पद्रुमादो भद्रां भोजनमपीठो परिगत विनता संस्था नंदनस्कंद संस्था दूर्भिर्बिभ्रद्रथांगम सदरमथ गदा पंकजे स्वर्णवर्णो भास्वनमौलिर्विचित्रा वर्णपरिगतः शास्त्रीये वो मुकुन्दः वः युष्मदादीनां श्रियैः धनादि विभवादि समृद्ध्यर्थं मुकुन्दः एवं विधा मुकुन्दः भवतां किं कुर्यात् दुग्धादिदीप वर्य प्रविलसत स्वरोद्यान कल्प पठ्यताम बॉबी जी जी दुग्धाभिदीप वर्य प्रविलितोद्यान कल्पद्रुमारो भद्रान् भोजनं पीठोपरिगत विनता नंदन कंद पंपा दोर्वी दुर्गधांग सदर मथगरा पंक दे वर्णवर्णो भापन मौली विचित्रा वर्ण परिगता तत् वो मुकुंदा दिक्पत्रे श्री रति कांति कौन हेतु ध्यानम स्पष्टम जातम ध्यानम वनिता नंदन स्कंदः गौरस्य स्कंदे न्यस्तपादः स्थितः क्षीरसागरे द्वीप क्षीरसागरे द्वीपस्य मध्ये स्वरोद्यान कल्पद्रुम इत्यादीनाम् अधस्तात् भद्राम्भो भद्र कमलस्य पीठे स्कंधस्य अस्य गरुडस्य स्कंधे समारूढ़ दोर्भिर्हस्ताभ्यां दर अथ शंखचक्रगदापदम इत्यादि धारयन् और स्वरवर्ण मौलिः मकुटादिभिः समलङ्कृतः मुकुन्दः भवतां श्रिये विभवाय स्यात् इति ध्यानं क्रियते अस्य श्रीरति धृतिकान्ति कोणगेषु मूर्तिश्च इष्टाभिमतो निधीषु विश्वक्सेन दिक्पतिं यजति दिक्पत्रेषु दशपत्रेषु दशदलेषु यद्वा अष्टदिशा भवन्ति उपरि यथा इति व्यावृत्य अष्टदलपदमे श्रीरतिः कान्तिः श्रीरतिः धृतिः कान्तिः और मूर्तयः भविष्यन्ति वासुदेव संकर्षण प्रतिनिधा अनेन किं लिखितम् अष्टदलम् एव
धृति कांति इत्यादिषु वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध गोविंदादीनां परतः शंखनिधि पद्मनिधि और पार्श्वयोः इंद्रादि दिक्पालानाम् अर्चनं क्रियते अष्टदल पद्म प्रकृत्य आराध्य च एवं विधिनाथ विष्णु पठ्यताम् आराध्य चैवं विधिनाथ विष्णुं मंत्रे पुनरपौर्णदिधिं करोतु श्रेविच्छिदुद्धोत तमिद्भिरल्भे आज्येन दोग्धेन च कर्पिशाच पृथगच्च ततं प्रमे भूत्वा कनकाब्दैरपि तर्पिते गुरौ च अभिषिच्चितभावबुद्ध्या उत्तान्मनोमेनं पुजपेद्यथा अप्यलक्ष्मी अस्य अक्षरलक्ष पर्यन्तम् अस्य जपः क्रियते पृथक् अष्टशतक्रमेण आहुतयः दीयन्ते और कनकाद्यैरपि तर्पिते तदनन्तरं सुवर्णादिदानेन गुरोः तर्पणम् अर्थात् गुरवे दक्षिणा दीयते अभिषिच्य तथा अभिपूज्य विप्रान् अभिषिच्य विप्राणाम् अभिषेकं कृत्वा तदनन्तरम् एतेषां पूजनादिकं विधाय प्रजपेद अष्टलक्षजपम् अस्य कुर्यात् द्रव्यैस्तैः प्रतिजुह्यात् दशांशमानैः आचार्यं तदपि प्रजवित् सप्राप्नोत्यपरिमितां श्रियं च कीर्तिं कान्तिं चाचिरमनुरज्यते च लोके दूर्वां घृतप्रसिक्तां जुहुयादयुतं नरस्तु हृदशिष्टैः आज्ये शर्मपुयुञ्ज्याद् दद्याद् गुरवे दक्षिणां शर्त्या पठ्यता अग्रे वक्तव्यम् परिभोजये च विप्रांस्तेतु दिने तत्थितो अपमृत्योरोगपापां विजित्य तद दीर्घमायुराप्नोति अनुदिनमादित्याभिमुखा प्रजपेद ऊर्ध्विकृतबाहुयुधा तस्य गृहे नगं वृद्धि चिराय संजायते शुष्कुधरा एवं प्रोक्तये प्रतिजपहुतार्ता दिविर्मन्त्रमेनं भक्त्या यो वा भजति मनुगो नित्यकातो चिरेण इत्यै पुत्रैर्भुवनधरणिपान्या विर्भिच्यतेता तादत्यन्ते परं परिसिद्धं परं धाम विष्णु प्रयामि विधानं महावराहधिरानं च एवं प्रोक्ते उत्तिष्ठ श्रीकर मंत्रस्य जपः प्रतिजप होमः अर्चना इत्यादिभिः भक्त्या यः प्रतिदिनं अस्य आराधनां करोति अष्टाक्षरमन्त्रस्य सोचिरेण शीघ्रमेव पुत्र धन धरिणी पृथिवी धान्यादिभिः स प्रहृष्टचेतः भूत्वा अन्ते परमपरिशुद्धं विष्णोः धामं प्राप्नोति इदानीम् इतः परं महावराहस्य पूजा विधानं वर्तते महावराह मंत्रस्य विधानं वर्तते वाक्यं प्रोक्त्वा रदाख्यं वाक्यं प्रोक्तं राख्यं तदनु भगवते युग्वराहं च रूपायेत्युक्त्वा व्याहृतीनाम् उपरि च पदये भूपतिक्तं च मेन्ते देहित्याभाट्टदान्तं सुमतिरथ पुनर्दाप्यक्वेकिहान्तं प्रोक्त्वा तारादिकोद्धरतु मनोवरं तं त्रयस्नेतदरणं ऋषित् भार्गवः प्रोक्तो अनुष्टुप् उदीरितः वराहो देवता चाप्य सते प्रियतमस्य उद्धारः कथं भवति आदौ तारः अर्थात् प्रणवः ओंकारः तदनन्तरं हृदयं नमः तदनन्तरं भगवते इत्यन्तं वराहरूपाय तदनन्तरं व्याहृदयः भूर्भुवस्वः तदनन्तरं पतये भूर्भुवस्वः पतये भूपतित्वं मे देहि तदनन्तरं स्वाहा अस्य मन्त्रस्य रूपं किं भविष्यति ओम नमो भगवते वराहरूपाय भूर्भुवस्वः भूपतित्वं मे देहि दापय स्वाहा ये त्रयस्त्रिंशदक्षरः मन्त्रः वराहस्य भगवतः भवति श्रवणम् ओम नमो भगवते महावराहाय ओम नमो भगवते ओम नमो भगवते भगवते वराहरूपाय वराहरूपाय भूर्भुवस्वः भूपतित्वं मे हि देहि देहि भूपतित्वं मे देहि दापय स्वाहा ये महावराहस्य मन्त्रं भवति
वाक्यं प्रोक्ता हृदाख्यम् अग्रे पठ्यताम्। ये तु जातं त्रयस्त्रिंशद् वर्णात्मकः मन्त्रः। ऋषिस्तु भार्गवः प्रोक्तो वृत्तिस्तु भार्गवः प्रोक्तो अनुष्टुप् छन्द उदीर्तं वराहो देवदातास्य कथ्यन्ते अङ्गान्यथा परं प्रत्येकशृङ्गो हृदयं शिरोऽपि व्योमोल्कतेजो अधिपतिशिखा च स्यार्दिक्तरूपः कवचं महादिद्रक्तोऽस्त्रमुक्तं स्वयमेव चाङ्गं ससप्तभिः पुनः षड्भिः सप्तभिश्चात् पञ्चभिः अष्टभिर्मूलमन्त्रार्णैः विदध्यात् अङ्गकल्पनाम्। ठीक। षड्भिः सप्तभिः मंत्र अवयवैः अष्टभिर्मूलमन्त्रार्णैः अङ्गकल्पनां कुर्यात्। अर्थात भगवतः मंत्रात्मकं विग्रहं परिकल्पयेत्। ओम नमो भगवते अव्ययाय नमः। वराहरूपाय शिरसि स्वाहा। भूरस्वपदे शिवाय षड्भुजित्वं मे देहि देहिदापय स्वाहा अस्त्राय फट्। एवं भवति अंगकल्पना अर्थात षडङ्गन्यासः एवं क्रियते। ध्यानं जानमूरापादमुत्यत्कनकमिव हिमपक्षपाजानुनाभे कंठादान कंठादानाविवन्नित्रं प्रभुमतशिरस्तागलं नीलवर्णं मौलर्भ्यो कंठाद आनाभि आनाभि कंठम आरभ्य नाभि पर्यन्तम् एवं पदच्छेदः भविष्यति। कंठाद आनाभिवन्नि प्रभमथ शिरसश्चागलं नीलवर्णं। कंठम आरभ्य नाभि पर्यन्तं कीदृशं वन्नी सदृशं रक्तवर्णं। चिरम् आरभ्य और गलपर्यन्तं नीलवर्णं। मौलैर्व्योमाभमाकं मूर्धनि स्थाने व्योमः नीलवर्णं। करलसदरि शङ्ख असिखेटं गदाशक्त्या खे इष्टाभीति हस्तं। कतिभुजा जाता अरि शंख चक्र असि खेट खेट इति भवति चर्म और गदा शंख चक्र गदा पदम और अष्टभिः असिखेटम असिखेट इति आहत्य कति भवन्ति षट्। करदल सदरि शंखासिखेटम गदा शक्त्याख्य गदा शक्तिः एवं अष्टभीति हस्तम अष्टाभीति हस्तम। इष्ट अभीति इष्ट वरदानम अभीति अभयदानम। तो वरदा अभीति के शंख चक्र गदा पद्म और भवति खड्ग खड्ग चरम गदा चरम और इष्ट इष्ट किं भवति वर वर और अभय मुद्रा एवं आहत्य कति जाता अष्टौ। तो अष्टभुजा भगवतः महावराहस्य भवन्ति। मौलौ व्योमाभमाकं गदा शक्त्या चेष्टाभीतिहस्तं प्रणमत वसुधोल्लासितं ष्टं वराहम्। दंष्ट्रं वसुधया वसुधा अस्य पत्नी भवति भगवतः वराहस्य भार्या भूदेवी भवति। तया दंष्ट्रा विलसित उल्लसितः तादृश यस्य स तं वराहं नौमि प्रणमत तं वराहं प्रणमत। एकं ध्यानं। द्वितीयं पठ्यतं सजलाम्बुवाहनिभमुद्यतदो हरिहं धराधर समानतुनं स्मृता हितवृत्तिकाधृतभुवं तथवा प्रविचिन्तयेत् सपदि कोलममम्। द्वितीयं ध्यानं वर्तते सजलाम्बुवाहनिभमुद्यतोपरि उद्यतदोः। जलाम्बुवाह नीलमेघसदृशम् उद्यतदोः भुज भुजः भुजद्वयम् एकेन भुजः परिघः सदृशं भुजं पुष्टं वर्तुलं परिघं धराधर समानतनुं। धराधरः पर्वतः पर्वतसदृशः यस्य कलेवरः दीर्घं विशालकायः सितदंष्ट्रिका धृतभुवं श्वेतदंष्ट्रेण अस्य उपरि भूमण्डलं लम्बायमानः विधृतं तु अथवा प्रविचिन्तयेत् सपदि कोलमं कोल वराहरूपं भगवन्तम् एवं विधं चिन्तयेत्। तो अस्मिन्
भुजा अष्टभुजा इत्यस्य कश्चित् आग्रहः नास्ति। दोः नाम भुजद्वयमेव। मूलाधारादिचक्रेषु कोलस्य विशिष्टध्यानम्। अग्रे पठतु। जी। हेन प्रख्यं पार्थिवे मण्डले वा निहाराभं नीरजेद्मे तदाहं वायोः कृत्स्नं दुःप्रदं वा दिवित्रं घोरं व्याप्तं तत्संस्थं यजेद्वा अट्टपत्रमत्तत् कैकल्पिकेन एकम् एकं तु अष्टभुजात्मकं ध्यानम् आसीत्। द्वितीये भुजद्वयमेव वर्तते, तत्र कश्चित् आयुधानां तत्र आग्रहः नास्ति। तृतीये षट्चक्रेषु मूलाधारे हेमप्रख्यं पार्थिवे मण्डले च मूलाधारे सुवर्णसदृशं भगवतः वराहः ध्यायते। वा निहारावं नीरजे ग्नेः तदावं। नीरजे अर्थात् जलमण्डले अवां मण्डले निहाराभं। निहारः भवति तुषार अन्धकारसदृशं। निहारः भवति ये देशभाषायां धुन्द इति नामधेय। तादृशं जलमण्डले तादृश वर्णयुक्तं भगवन्तं महावराहं स्वादिष्ठाने और जलमण्डले ध्यायेत्। नीरजे अग्नेस्तदाहम्। अग्निमण्डले नाभौ मणिपूरकचक्रे अग्निसदृशं वराहस्य भगवतः ध्यानं कुर्यात्। वायु कृष्णं द्युप्रभं वा दिविष्ठं। वायुः अनाहते अनाहतचक्रे वायव्यचक्रे भगवतः महावराहस्य वायुव्यात्मकं रूपं ध्यायेत्। हेमप्रख्यं मण्डले हेमप्रख्यं दिविष्टं द्युप्रभं। दिविः स्वाधिष्ठान विशुद्धिचक्रे भगवन्तं वराहं कीदृशं ध्यायेत्? आकाशवर्णम् अर्थात् नीलवर्णम्। दिविष्टं द्युप्रभं वा दिविष्टं क्रोडं व्याप्य। तो आज्ञाचक्रे सत्यादिलोके लोकं व्याप्नुवानः भगवान् महावराः सच्चिदानन्दरूपः आज्ञाचक्रे ध्यायते। अर्थात् साधकः महावराहस्य ध्यानसमये स्वशरीरम् अपि ब्रह्माण्डस्य प्रतिकृतिं मम शरीरं ब्रह्माण्डस्य प्रतिकृतिः वर्तते इति ध्यायन् महावराहस्य रूपं तत्तत् चक्रेषु तत्र षट्चक्राणामपि पृथिवी भूर्भुवः स्वः महाजन तपः सत्यम् इत्यादि लोकेभ्यः षट्चक्राणां सप्तचक्राणां वा अन्वयः कैश्चित् क्रियते। एवं महावराहस्य षट्चक्रेषु तत्त्वावच्छिन्नत्वेन भगवतः महावराहस्य चिन्तनं क्रियते। यन्त्रं देवतानां वराह ये चिन्तनं यद्भवति स्थूल शरीरस्य स्थूलं ध्यानम् एवं विधा भवति। सूक्ष्मं ध्यानं भवति अष्टदलकमलं निर्माय तस्य कर्णिकायाम् अपरं वृत्तं विलिख्य तस्य कर्णिकायां पुनः अपरं वृत्तं विलिख्य अर्थात् वृत्तत्रयम् और अष्टदलं भवति आहत्य भगवतः महावराहस्य यन्त्रम्। अष्टपत्रमथ पद्ममुल्लसत्कर्णिकं विधिवदारचय्य च मण्डलं रविसहस्रसन्निभं सूकरं यजतु तत्र सिद्धये। अत्र सूकरम् इति सुष्ठु करोति इति सुकरः। सूकरः छान्दसः प्रयोगः सूकरः। तो भगवतः सूकरस्य वराहावतारस्य एकं वृत्तत्रयं निर्माय अग्रे अष्टदलपद्मं विधिपूर्वकं तत्र विधिवत् आरचय्य इत्यर्थः भवति। यद् केसरेषु पद्मदलेषु क्वचित् क्वचित् न्यूनातिरेकं मा भूत्। विधिपूर्वकं यदि षट्कोण एकं चतुष्कोणं लिखित्वा पुनः तस्य चतुष्कोणं लिखित्वा तस्य अभ्यन्तरे तस्य परितः तं विभजन् चतुष्कोण अपरं चतुष्कोणं लिखित्वा तत्र अष्टकोणेषु दलान् निर्मीयत। तो तत्र दलेषु क्वचित् न्यूनातिरेकित्वं न भविष्यति और सर्वेषां यथावत् पूर्वादिदिक्षु सर्वेषां व्यवस्थितिर्भविष्यति इत्येव विधिवत् आचरणं विधिवत् आरचय्य। प्रागदक्षिणप्रत्युत दिशासु चत्वारि चाङ्गानि यजेत् क्रमेण अस्त्रं विदिक्षूर्ध्वमधश्च चक्राणि अस्त्राणि पूज्यानि वराहमूर्ते।
तो अत्र वराहादिमूर्ते ये चक्राणि अष्टायुधानि सन्ति ते प्रागादिदिक्षु कति सन्ति चत्वारि अङ्गेषु अन्यानि और उपरि अधः इति आहत्य दिक्षु चक्रादि शंखचक्र गदा पद्म खेट शक्ति खेट शक्ति खेट चरम शक्ति और वरदा भय इत्यादि तत् एतेषां ध्यानं कुर्यात् प्रागादिदिके वाराहमूर्ते चत्वारि अङ्गानि क्रमेण तो अङ्गानि भविष्यन्ति हृदय शिरा शिखा कवच नेत्र अस्त्र एतेषां क्रमेण प्रादक्षिण्यादि प्रत्युगदिक्षु प्रत्येकदिशासु विदिक्ष च यजेत ऊर्ध्वं मदः च अस्त्रं चक्रादि अस्त्राणि पूज्यानि अग्रे पठ्यताम् अरिहंत कृपाण ठेठ पतंग संज्ञान प्रगदा शक्तिवरा भया व्याप्य हरिपूज्य दिशा दीपान्विता वरगंधाक्षत पुष्प धूप दीपै दृष्टायां वसुधारैर्नगरा कन्यापगा हुंकृतौ वागीकी प्रतितेगिलो रविधु बहवोत्दत्तान्यो उक्षौ पूर्वथवोद्दिका प्रतिपटे दत्तौ दिशौ पादयो पद्मोत्तो हृदये हरिः प्रपुगमी पूज्या मुखे शङ्कर हे शंकर अस्य महावराहस्य भगवतः विश्वात्मकं रूपं यथा एकादशमेऽध्याये भगवतः विश्वरूपदर्शनम् अभूत् तद्वदस्य भगवतः वराहस्य यज्ञवराहस्य यद्वा देव्याः वराहस्य ये वैष्णवपक्षे वराह समर्च्यते देवी पक्षे वाराही समर्च्यते ग्रहीतो ग्रमः चक्रदंष्टोद्धृतवसुन्धरे वराहरूपिणी शिवे नारायणी नमोस्तु तो दंष्टायां वसुधायां सशैल नगर अरण्यापगा हुंकृतौ वागीशी तस्य हुंकृति होम बीजम अपि वराहस्य बीजं भवति तस्मिन् वाग्देवता निवसति श्वास प्रश्वास श्वासे वायुः रविविधुः रविः सूर्यः चंद्रमा अक्षिणी अक्षिणी बाहवो दक्षान्ययो दक्ष और वामो बाहो वसवः रविविधुः बाहवो च रविविधुः इति लिखितम् और कुक्षौ वसवः अष्टौ वसवः श्रुतिपथे दशदिशाः दृशोः दस्रौ दस्रौ अश्विनौ दृशौ पादयोः ब्रह्मा पदमोत्थः ब्रह्मा हृदये हरिः मुखे शंकर एवं तस्य महावराह मंत्रस्य भूपतित्वम् इत्यादि मंत्रस्य ध्यानात् जपादि अवसरे भगवतः वराहस्य सर्वदेवात्मकं विग्रह सर्वदेवात्मकत्वं चिन्त्यते एवं काले कोलमभ्यर्चयित्वा जप्यो मन्त्रो असौ पुनर्लक्ष्य संख्यं होमं कृत्वा ददशांशयित्य पद्मैस्त्रिस्वाद्वक्तैः प्राप्नुयात् भूस्मृद्धि एवं काले अर्थात एवं प्रातरादि काले कल्य एव कौलं भगवतं वराह मूर्तिं समर्च्य अस्य मंत्रस्य 1,00,000 परिमितं जपः क्रियते तदनन्तरं तस्य दशांशं होमः भवति तस्यापि दशांशः ये मार्जनं पद्मैः स्त्रिस्वादयुक्ते त्रिमधुरयुक्तैः पद्मैः होमं क्रियते और प्राप्नुयात् भूसंवृत्तिमस्य फलं भूपतित्वं भूमिः लाभः भवति एवं काले की प्रातरेव तो ध्यान भेदेन कामना भेदेन ध्यान भेदः तब किं बहु कि ध्यानादपि सन्निधिर्मन्त्र जपाच्चाध्वरो अधरो भवेत् सधरः अधरो भवेत् सधरः अधरः यस्य कश्चित् आधारः नास्ति सधरः तत्र भूमि अधरः भूमिवर्ज्यः भूमिहीनः अपि भूमिं प्राप्नोति जपपूजाहुति विधिभिर्मंशु नरो धनधरेन्द्रियावान् स्यात्
धन और धनधरा धनं प्राप्यते, भूमिलाभः भवति, इंदिरा लक्ष्मी अपि प्राप्यते। इदानीं चतुरस्रादियन्त्रेषु ध्यानफलम् पठ्यताम्। द्वातः पं भू गृहेतु भूमतुलतरां वारुणे शान्तिमुत्तराज्ञे ये वक्तकृता दिक्मनिलपुरस्थो यं तातानादि रक्षां व्योम्नोरिभूत ग्रहविशुद्ध दुरितेभ्यो अनिलाग्निवोष्मेनां युद्धे वह्निरयोर्वै जयमपि सुतरां संविधत्ते वराः। संविधत्ते वराः। चतुरस्रयन्त्रेषु ध्यानस्य फलम्। भूग्रहे यदि ध्यायते तो बहु पृथिवी भूमिलाभः भवति। वारुणे शान्तिमुच्ये। वारुण अर्थात् पश्चिमदिशायां यद्वा वारुणे भगवतः वराहस्य ध्यानं विधाय बहु शान्तिः प्राप्यते। अग्निकोणे यदि ध्यानं क्रियते तर्हि वश्यं भवति, कीर्तिः अपि भवति। और अनिल वायव्ये पुरस्थो अयम् उच्चाटनादिकं सिद्ध्यति वायव्यकोणे। व्योमनो रक्षां व्योमनोरिभूत परिभूतानाम् अराणाम् यथा शत्रूणां ग्रह विष दुरित इत्यादीनां अनिलाग्न्यौश्च पीडा। व्योम इति व्योमे वायुमंडले आकाशमंडलस्य अभ्यन्तरे यदि अस्य भगवतः वराहस्य वराह यन्त्रस्य पूजनं क्रियते तत्र तत् फलं प्राप्नोति। युद्धे वह्निरयोर्वै युद्धसमये वह्निरयोर्वै षड्कोण वायुमंडले ध्यानेन युद्धे विजयी भवति। वह्निरयोर्वै जयमपि सुतरां संविधत्ते वराह। भगवान् वराह तस्य विजयाय भवति। तो एतावता वराहमन्त्रस्य जपः, मन्त्रोद्धारः, यन्त्रः, तत् यन्त्रेषु केषां देवतानां पूजनं भवति और कस्मिन् कोणे वराहमन्त्रस्य जपेन किं किं फलं भवति इति मीमांसितो। इदानीं पुनः श्रीकरमन्त्रे आगम्यताम्। उत्तिष्ठ श्रीकर इति मन्त्रे पुनः हरिस्थैर्गेष्टम्यामदसितरुचौ कोलववृषासितं गव्यै सर्वैः उद्देशे इत्तिक्षु वराहमन्त्रस्य पूजनस्य फलम् उक्त्वा इदानीं काले कस्मिन् वासरे किं किं भवति अस्य हरिस्थे अर्घे हरिः भवति सिंहः। हरिः सिंहः भवति। हरिस्थे अर्घे सिंहे यदि यदानीम् अर्कः सिंहार्के अष्टम्यां सितरुचौ सितपक्षे शुक्लपक्षे कोलवपुषा सितां गव्यै कोलवपुषा सितां गव्यै श्वेतवगव्यादिभिः सर्वैर् युतम् अयुतं जप्तम् अपि शिलाम् तत्र कोलवपुषा य कोलरूपशिला वराहशिला भवति। यदा बद्रिकाश्रमे वराहशिला वर्तते यद्वा शालग्रामशिलायाः वराह इति भेदः क्वचित् प्राप्यते। सर्वम् अयुतजप्ताम् अपि शिलाम् उदकवक्त्रो मन्त्री मनुजप रथः स्थापयतु ताम्। तो शिलाम् अभिमन्त्र्य ये शालग्राम शिला वराह सदृशी होती यद्वा यां काम् अपि शिलाम् आदाय तां शिलां सर्वगव्यैः श्वेतगव्यैः अयुतं मंत्रं जप्त्वा तां शिलाम् उदकवक्त्री मनोः अर्थात् वराह यत् भवति भूपतित्वं देहि दापय इति मंत्रम् अस्य मंत्रं जपन् तां शिलां यत्र क्वापि स्थापयति
तत्र क्षेत्रेषु दुरितमरिनिरोधं शमयति। तत्र द्रुतं जपिति एव आशुः एव अरिनिरोधं शत्रुभिः यत्तत्र विघ्नयन्त्रं न्यस्तं यद्वा भूमेः तत्र हस्तगतं कृतं तत्सर्वं शमयति। भौमे वारीत भानुदयमनुजपवान् संगृहीत्वा मृदं संकोलात्मा वैरुद्धादपि व कुशलतः संच कृत्वा गुणांसम् एकं जातो विलम्प्यात् पुनरपरतरं पाकपात्रे तथान्यात् तोये तस्मिन् सदुग्धे प्रतिपचतु हवि संस्कृते हव्यवाहि। तदनन्तरं भगवारे शुक्रवासरे दिवि प्रातःकाले मृत्तिकां मानीय तेन हविः निर्मीयते। तो तया मृत्तिकया होमः क्रियते। हुते सति प्रेत विताल पिशाच डागनी इत्यादि ये भूमिं ये भूमिं परिगणन्ति अर्थात् भूमिं ये तत्र बाधां कुर्वन्ति येभ्यः तेषां कृते तस्मात् एव मृत्तिका निर्मितेन हविषा बलिं दद्यात्। तो एवं सप्त बृहस्पति शुक्रवार पर्यन्तं कृते सति उत्पातः भूमि विषयकं विवादः और भूमि विरोधीनां यह भूमिवादः क्रियते अर्थात् ये भूमिः सर्वेषां ये अहमहमिकया ये भूमिम् अन्यायेन भूमिं जिघृक्षन्ति तेषां निग्रहः भवति। यद्वा भूमि विवादः नश्यते क्वचित् कोर्ट कचेरी इत्यादौ भूमिवादः चलति तस्य समाधानं जायते। क्षेत्रादिवृद्ध्यर्थं नृपतर्समिधाधामयुतं मन्त्रेणानेन योनेन मन्त्री गृहयात्रास्य न सीदेत क्षेत्रादिकमपि वर्तते क्रमशः। अनेन वराहमन्त्रेण नृपतरुसमिधा ये अमल्तास् इत्यस्य 11,000 अयुतसमिधा नाम होमं करोति सस्य गृहस्थे स्थितिः अतीव शोभनं भवति। गृहस्थं तस्य योगक्षेमः सम्यक् चलति और तस्य भूमिवृद्धिम् अपि शनैः शनैः भवति। अष्टोर्ध्वशतं मन्त्री दिनषु याजुहोति शालीभिः सतुवत्सरेण मन्त्री विराजते व्रीहिपुञ्जपूर्णगुरुः पूर्णगृह। अष्टोर्ध्वशतम् अष्टाधिक 100 वारं यः प्रतिदिनं शालीमञ्जरी शालयः शाली भवति तण्डुलं तो शालीभिः यः प्रतिदिनम् अष्टोत्तरशतहोमं करोति स वत्सराभ्यन्तरे सः व्रीहिपुञ्जपूर्णगृहे विराजते। तस्य गृहे धनधान्यस्य कापि अन्यूनता न भवति। अग्रे पठ्यताम्। ततोवत्सरेण मन्त्री विराजते व्रीहिपुञ्जपूर्णगृह मन्त्रेणानेन सर्पी जुहुरशतं मण्डलात् स्वर्णसिद्धि स्वाभक्ते माञ्जलिन्या अपि कुसुमसहस्रेण वा वाक्काञ्च लाजानां कन्यकाया अपि च मधुरीजां होमतो वाञ्छिताया सिद्धिरक्तोत्पलानाम् अपि मधुरैजां स्याद् समग्रा। मन्त्रेणानेन सर्पिर्जुहोतदशशतं मण्डलात् स्वर्णसिद्धि। यदि 1,000 यदि अनेन घृतस्य आहुतयः दीयन्ते केन वाराही मन्त्रेण तेन एक मण्डले 40 यद्वा 30 दिनाभ्यन्तरे सुवर्णलाभः भवति। स्वादुवक्तेनाञ्जलिन्या स्वादुवक्तः त्रिमधुरेण अभ्यक्तम् अंजलिन्या अभिकुसुमसहस्रेण वाससाश्च शुभ्रवाससे वस्त्रेण और 1,000 कुसुमेभ्यः यः होमं करोति तस्य वाससां च प्राप्तिर्भवति।
राजानां कन्यकाया अपि च मधुयुजां होमतो वाञ्छितायाः सिद्धि रक्तोत्पलानां अपि मधुरयुजां स्यात् भृताच्छ्री समग्राः। अस्य काम्यप्रयोगे अच्छा अंजलिनी नाम कश्चित् पुष्पं भवति। अंजलिनी पुष्पेण त्रिमधुरयुक्त अंजलिनी पुष्पेभ्यः होमेन 1,000 होमेन महार्घवस्त्राणां प्राप्तिर्भवति। मधुयुक्त लाजाहवनेन अभीष्टकन्याया लाभः भवति और बहुमूल्य पद्मरागादिमणीनां त्रिमधुरयुक्त लाजायाः हवनेन सर्वविधा समृद्धिः प्राप्यते। तो अत्र होमः वराह बीजोत्थारः। पुरा यदासीत् त्रयस्त्रिंशद्वर्णः वराह मनुः आसीत्, इदानीं वराह बीजः। दण्ड्याधीशो व्योमासनस्थो वाराहमुच्यते बीजं। दण्डी अनुस्वारः। दण्ड्याधीशो अर्घीषः हकारः, दण्डी अनुस्वारः और अर्घीषः ऊम ऊम। व्योमासनस्तु व्योमयासनं निबध्य यः स्थितः तस् व्योमो भवति हम और तस्मिन् होम इति भवति वाराही बीजम्। अनेन मन्त्रेण विधिपूर्वक साधनया अनुपमसिद्धिः प्राप्यते। वराह बीज यंत्र निर्माण विधि। तारे ममपि लिखित्वा अममपि लिखित्वा तद्बाह्ये नलपुरं समापुटितं तद्बाह्ये चतुर्दलमब्जं स्यात् तद्बहिः तथाष्टदलं बाह्ये षोडशपत्रं मण्डलमाखण्डलीमपि बाह्यं सुगरबीजे साध्यक्षेत्राख्यं चक्रमन्त्रमस्त्रिषु। एक आर्या वर्तते। यन्त्रम् ईदृशं भविष्यति एवं बाह्ये अष्टदलं तस्याभ्यन्तरे षोडशदलं पत्रलोकितं तस्याभ्यन्तरे षोडशदलं तस्याप्यभ्यन्तरे चतुर्दलं तस्याभ्यन्तरे षट्कोणं तस्याभ्यन्तरे वराहबीजम् ओंकारः क्षरौं व न हों व। एवं मन्त्रं निर्माय तत्र मनोवर्णैः विदर्भिताः भिश्च साध्य पदलिपिभिः साध्य तत्र अग्रे लिख्यते अमुकस्य अमुकं देवदत्तं स्तम्भै यद्वा देवदत्तम् उच्चाटे इत्यादि साध्य मनुवर्णैः साध्यपदलिपिः क्षमाबिम्बश्चतुश्चूणे चतुष्कोणं निर्माय गर्भसाध्याक्षरं भूबीजं तत्र साध्याक्षरं प्रायशः यस्य निमित्तं भूम्यादिकामनया यस्य निमित्तं अनुष्ठानं क्रियते तस्य स भवति अत्र साध्यः। क्षमाबिम्बचतुष्कोणे गर्भसाध्य अक्षरं भूबीजम् अष्टसु शूलेषु यथा तथा वाराहं वायुधेन संयुक्तम्। तो एवं वाराह वायुधेन वाराहं वा आयुधेन संयुक्तम् अस्य परितः त्रिशूलं निर्मीयते। एक द्वि त्रि चतुः पंच खट अष्टसु शूलेषु तथा वराहं वायुधेन संयुक्तं तथा वराहं वा वैकल्पिकं वा आयुधेन आयुधेभ्यः शंखचक्र गदा पद्म खेट धनो अतो वर और अभय अत्र न सन्ति। यतो हि आयुधेषु तेषां गणना न भवति अतएव षट् दिक्षु षण्णामेव तावत् अत्र न्यासः क्रियते। तथा वराहमिति साध्यनाम सहितं सर्वादो भूबीजं ग्लौं महावराह बीजं हों और साध्याक्षराणि अमुकस्य देवदत्तस्य वा और तदनन्तरं यंत्र अस्मिन् एवं विधे लिखिते यंत्रे
भगवतः महावराहस्य पूजनं क्रियते। यन्त्रोल्लेखन केन केन द्रव्येण कस्योपरि लिख्यते? लाक्षा कुङ्कुमचन्दन चन्दन चन्दन लघु कर्पूरे लघु अगुरु लघु अगुरु अगुरु कर्पूरैः सरोचनैः विलिख्येत। कोशकृदम्भो युक्तैर्लेखन्या कोशकृत गोशकृत गोमयेन गोमयजलेन युक्तैः लेखन्या हेमया हेमलेखन्या शुद्ध देशकालादीन् संशोध्य तदनन्तरम् अस्य लेखनं क्रियते। तो अस्य एवं विधे लिखिते यन्त्रे यदि पूजा क्रियते तेन सुवर्णप्राप्तिः राज्यप्राप्तिः रजतफलके ग्रामसिद्धिः ताम्रे साहस्रस्वर्णसिद्धिः भुजदललिखितं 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 यद्वा चतुर्षु भुजदललिखितं चाशु संसारयात्रां क्षौवे लावं भरायाः पिचुतरु फलगे कार्यसिद्धिं ज्येष्ठां मंत्रं सप्त। अच्छा जी, अग्रे पठ्यतां भवि जी। कस्य पूजनेन सौवर्णे राज्यसिद्धिं कस्मिन् फलके स्थापयित्वा का सिद्धिः प्राप्यते तत् पञ्चचत्वारिंशत्तमे श्लोके लिख्यते। सुवर्णफलके स्थापिते सति राज्यसिद्धिः रजतफलके स्थापिते सति ग्राम्यसिद्धिः ताम्रफलके स्थापनेन एकसहस्र स्वर्णमुद्रा प्राप्यते। भुजदललिखितं भुजदल इति मन्ये भुजदल भविष्यति भोज्यपत्रम्। चाशु संसारयात्रा क्षौमयी लाभं पट्टवस्त्रे सिल्क इत्यस्मिन् लिखित्वा भूमिलाभः भवति। पिचुतरुफलके पिचुः यत्र पिचुः भवति पिचुतरुफलके निजेष्टां कार्यसिद्धि पीचु नाम कश्चित् काष्ठविशेषः वृक्षविशेषः तस्य फलके लिखित्वा कार्यसिद्धिर्भवति। मन्त्रं संजप्तमेतत् घृतहुतकृतसम्पातपातं करोति। संजप्त क्लिप्तम् इति क्वचित् विवरणकारेण मन्त्रं संजप्तमेतत् तत्र यन्त्रं संजप्त क्लिप्तम् इति अस्य यतो यन्त्रस्य प्रसङ्गः वर्तते तो अस्य यन्त्रस्य जपतर्पणादिभ्यः उक्तं फलं प्राप्यते। उक्तं फलं किं तत्र सम्पाताहुतिः भवति निर्णयजलं वराहाय भगवते यदन्नमः एवं तत्र प्रोक्षणी परितातः संस्रवः क्रियते। तस्य संस्रवेण घृतेन तत्र यन्त्रम् अभिमन्त्र्य यदि तस्य धारणं क्रियते तर्हि सर्वापि अभिलाषा कामना पूर्यते। मन्त्री समास्थाय वराहरूपं साध्य प्रदेशे निहनेच्य यन्त्रं निराख्यराशाौ अभिवाह्य कोलम् अंगानि दिक्षु क्षिपितां तदावत्। तो साधकः यां भूमिम् अधिगन्तुमिच्छति तां भूमि स्वयं वराहरूपम् आत्मानं भावयित्वा तस्य भूमौ राशिस्थानं संश्रुत्य तत्र परितः अंगदेवतानां पूजनं कृत्वा वराहयन्त्रं निर्माय तत्रैव निखनेत। यन्त्रमं रक्षायै रोगग्रहवैकदेषु जन्तूनां संयज्य शिरसि बध्यात् सतुनिहरो सतु नीरोगस्त्वय अयत्नतो भवति। अनेन यन्त्रेण रक्षा भवति, रोगाणां नाशः भवति, ग्रहवैकृतजन्तूनां येषां विकाराः अपि नश्यन्ति,
और ये संयज्य गजनादिकं कृत्वा शिरसि अस्य यन्त्रस्य वहनेन धारणेन विनैव यत्नम् अर्थात् औषधादिसेवनं विना एव नीरोगः स्वस्थश्च भवति। एवं प्रणनिगदितो वराहमन्त्रो यस्त्वेनं प्रवजति नित्यशो जपात्यैः स प्राप्नोत् अखिलस्य सकलमही समृद्धिमस्मिन् देहान्ते हरेः परं पदं यत्। तो इत्येव वराहमन्त्रस्य आराधकः स बहु जमींदार भवति और समृद्धः जायते और प्रेत्य तदनन्तरं स तु किं भवति विष्णोः परमं पदं प्राप्नोति। यथा नृसिंहमन्त्रस्य व्याख्यानं वर्तते श्वातेषाम्। विद्यायाः चक्रस्य निरूपणं कृत्वा चक्रस्य महात्म्यम् उक्त्वा तदनन्तरं अस्य सम्प्रदायाः कति सन्ति तत् किमपि मीमांसितम्। इह विद्यायां त्रिषु अपि बीजेषु अन्तःस्था तृतीयमस्ति। सम्प्रदायस्य कश्मीरोद्भूतत्वात् योगिनी प्रधानतया विद्यायाः प्राकृतभाषाविशेषात् च यथा सम्प्रदाय तस्य व्यवहार इति उद्देश्यः। तो विद्यायाः तत्र बिन्दुः इत्यादीनां विसर्गः बिन्दुश्च विसर्गश्च केवलविसर्गः केवलः बिन्दुः इत्यादि स्वगुरुक्रमम् अनुसृत्य एव अस्य विद्यायाः अनुष्ठानं करणीयं। तत्र सम्प्रदायबलम् एव मुख्यं न तु दृष्टानुकारित्वम्। एवमेषा महाविद्या महात्रिपुरसुन्दरी संस्कृतैव महादेवी त्रैलोक्या वशकारिणी एतया एतस्य चक्रस्य साधको अर्जनमाचरेत्। तो महात्रिपुरसुन्दरी विद्या संस्मृत इव स्मरणातीव त्रिलोकीं वशम् आनयति। अतएव एतया एव अनया एव विद्यया साधकः चक्रस्य अर्जनम् आरभेत्। बिन्दुमालिनी कारणस्य पर्यायं परमेश्वरी शक्रव्योमानलार्णाये मायाबिन्दुईश्वरादयः यथा स्थिताश्च तत्तथ्याः वाग्भवः स निराविलः द्वावन्यो कामशक्त्याख्यो वर्णो निष्ठीजितात्मनो। तत्र बीजत्रयाणाम् अत्र त्रिबीजात्मिका महाविद्याया अत्र संकेतः वर्तते। कासा विद्या महात्रिपुरसुन्दरी वाचिका। तत्र वाच्यवाचयोर् एवं मूलविद्याम् उद्धृत्य तस्याः सामर्थ्यं वर्णयति। संस्मृत एव महादेवी त्रैलोक्य वशकारिणी। स्मृतिमात्रेण इयं विद्या त्रैलोक्यं तत्र स्मृतिमात्रेण अपि दीक्षितविषय एव वर्तते। यदा प्रोक्तम् अघोरस्वच्छन्दतन्त्रे अघोरमन्त्रस्य स्मरणेनैव महापातक ब्रह्मत्यादि महापातकानां नाशः भवति। तो तत्र दीक्षासमये गुरुणा उपदिष्टः श्रवणेनैव उच्चारणेनैव भवति। एवं दीक्षितविषये दीक्षितेन यदि विद्यायाः उच्चारणं क्रियते स्मरणं क्रियते तस्य सर्वेषां किं भवति संस्मृत एव त्रैलोक्य वशकारिणी। त्रैलोक्यवश्यं दीक्षितविषय एव भवति। एवमेतस्य चक्रस्य साधको वर्जां समारभेत् यस्तावद् अस्यां त्रैलोक्यमोहिनीयां महाविद्यायां कल्याणदेशिककटाक्षतो लब्धचतुर्विधाभिषेकः। अत्र चतुर्विधो विषेकः मन्ये सन्ध्यातर्पणसौमित्रो लब्धचतुर्विधाभिषेकः भवति प्रतिमन्त्रे गणपत्यादिक्रमे यद्वा अन्यक्रमेषु प्रौढादि निर्वाणोल्लासः प्रौढोल्लासः और यौवनोल्लासः इत्यादिषु बालोल्लासः यौवनोल्लासः प्रौढोल्लासः निर्वाणोल्लासः इति चतुर्विधाभिषेकः। संध्या तर्पण सवित्री द्वाहा स्थलोकपाला वास्तु श्वासनादि
सवर्या पुरस्सरं कृतन्यासमण्डलः तस्य त्रिमातृसुन्दर्याः चक्रस्य अर्चां समारभेत् प्रारभेदित्यर्थः। तत्र सन्ध्यावन्दन न्यासमण्डलार्घशुद्धिपर्यन्तं महातृसुन्दरी कल्पलतायाम् उक्तप्रकारेण तिष्ठति। एवं मन्त्रप्रमेयनिरूपणं कृतम्। इतः परं पूजामुद्रादिक्रमेण तदङ्गभूतं दृष्टम्। चक्रराजम् अनुद्य तस्य महात्म्यम् उक्त्वा तदनन्तरम् भवति पूजायाः उपक्रमः। पूजा कथं क्रियते तद्भवति। कुङ्कुमारुणदेहस्तु वस्त्रारुणविभूषितः। ये त्रैपुरीकृतविग्रह अत्र साधकः स्थिरमानसः मनस्सङ्कल्परक्तो वा। अत्र वा इति द्विप्रकारः भवति। एकस्तु भवति छिन्नसङ्कोचसङ्कटः, चिदम्बुरिमहाभोग छिन्नसङ्कोचसङ्कटः। तत्र शिवात्मैक्यं परिभाव्य शिवोऽहम् इति मत्वा तत्र सचन्दन ताम्बूलादिभिः आत्मानम् अलङ्कृत्य शिवोऽहम् इति भावयन् चक्रार्चनम् आरभे। यदि मनः सङ्कल्परक्ता वश्यादिकामनया यद्वा कश्चित् द्रव्यादिकामनया तत्तत् कामनाभेदेन यादृशं चक्रार्चनं विहितं तत् कुर्वाणः इति भवति। मनः सङ्कल्परक्तो वा वैकल्पिके। साधकः कीदृशस्य सर्वशृङ्गारवेषाढ्यः क्व क्रियते सर्वादौ कुङ्कुमारुणदेहस्तु कुङ्कुमेन तस्य शरीरं रक्तवर्णं स्यात्। वस्त्रारुणविभूषितः रक्तवस्त्रं धारयति। त्रैपुरीकृतविग्रहे केवलं देवी ये श्रीचक्रार्चनं कुर्वन्ति तेषां कृते रक्तवासांसि विधीयन्ते। वस्त्रारुणविभूषितः ताम्बूलपूरितमुखो रक्तताम्बूलेन रक्तवर्णताम्बूलेन मुखं सम्पूर्य धूपामोदसुगन्धितः। कर्पूरक्षोददिगधाङ्गो कर्पूरक्षोदश्चूर्णं। कर्पूरस्य चूर्णेन तस्य शरीरे सुरभिगन्धादि इत्यादिकम् आयाति और मनुष्यगन्धः पीयति। रत्नाभरणमण्डितः रत्नानाविधरत्नेभ्यः ग्रैवीयक अंगद किरीट इत्यादिभिः मण्डितः रक्तपुष्पावृतो योगी रक्तपुष्पमालिकया अलङ्कृतः रक्तगन्धानुलेपनः रक्तगन्धादिभिः उपयुक्तगात्रः रक्तासनोपरि उपविष्टः लाक्षारुणगृहस्थितिः। लाक्षासदृशम् अरुणगृहे निवसन् सर्वशृङ्गारवेषाढ्यः त्रैपुरीकृतविग्रह स्वशरीरं त्रैपुरीकृत। शरीरे यथा स्थूलशरीरं भवति तद्भवति चतुर्दशार षोडशार अष्टदलं। षोडशदल अष्टदलं भवति स्थूलशरीरम्। अस्य नाम भवति शरीरचक्रं। द्वितीयं भवति प्राणचक्रं नाभिस्थाने। तत्र भवति प्राणचक्रं चतुर्दशा दशारद्वयं प्राणचक्रम्। और तृतीयं भवति बुद्धिचक्रं। बुद्धिचक्रम अष्टार त्रिकोण और बिंदुः। तो एतेषां चक्रात्मनो आत्मनः चक्रेण चक्रराजेन सह ऐक्यं विभावयन् भवति त्रैपुरीकृतविग्रहः। मनः सङ्कल्परक्तो वा मनसा एव सर्वरक्तं लौहित्यमित्येतस्य सर्वस्य विमर्शः इति भावनोपनिषत्। अत्रास्याभिप्रायः ताविवर्तते अरुणया पिङ्गाक्षा एका हन्या सोमं क्रीणाति ये तत्र गौ इति प्रसंगे गोदानादि प्रसंगे तदत्र भूप्रदेशे समे शुद्धे गोमयेनोपलिप्यते। समे तद्दे गोमयेनोपलिप्ते भूप्रदेशे पदर संकीर्णे धूपामोद सुगन्धिते सिन्दूररसा देवी कुङ्कुमेन अथवा पुनः सिन्दूरचूर्णेन कुङ्कुमेन आलिखेत प्रथमं चक्रं समरेखं मनोहरं। प्रथमं चक्रं समरेखं तत्र रेखादिषु न्यूनादि वक्र ऋजु इत्यादि प्रसंगः न स्यात्, वक्रता न स्यात्। समत्रिकोणशक्त्यक्रं श्रीचक्रे ये केचन त्रिकोणाः त्रिकोणानां समत्वं स्यात्। सर्वेपि समानरूपत्रिकोणाः भवन्ति। समत्रिकोणशक्त्यग्रं समाश्रमति सुन्दरम्। अस्रः तत्र अरः अपि अतीव सुन्दर और सर्वथा अपि तत्र वैषम्यं न स्यात् इति अभिप्रायः।
ध्यात्वा पुरत्रयं देवी बीजत्रय समन्वितं बीजत्रयं त्रिदारी वा बाला वा सर्वाद्य विद्या देवी करशुद्धिं कारयेत् सर्व आद्य विद्या करशुद्धिम् अमामसः सर्वाद्य विद्या तत्र उद्धारपक्षे यद्यपि अमांसा वर्तते तथापि अस्य अर्थात् नावली ऋषिवर्षिणी उभयोः मते अमांसा इत्यस्य अपि बालाबीज एव अर्थात् उद्धारः अपि बालाबीजरूपेणैव तो अनेन सर्वविद्या सर्वाद्य विद्या देवी करशुद्धिं तु कारयेत् तद आत्मासनं दत्यात् अस्य अनन्तरं सर्वरक्षाकरी विद्या भवति अनेन केवलं सर्वरक्षाकरी विद्या एव तावत् अत्र लिखितम् उपन्यस्तं तथ आत्मासनं दत्या चक्रासनं तत्र आत्मासनाय नमः चक्रासनाय नमः सर्वमन्त्रासनाय नमः साध्यसिद्धासनाय नमः इति आसनानि वहन्ति तदनन्तरं रक्षा तत्र अस्माकं तु रक्षां विधाय आसनानि दीयन्ते तत्र विक्रमः इहापि गुरुक्रमः एव अत्र अनुसरणीयः न तु पुस्तके या तु न जाने किं किं लिख्यते अस्य सार्धत्रिभिः जातः कुङ्कुमारुणा अथ पूजामखी प्रायशः सर्वं वस्तु जातम् अरुणाधिकरणपूर्व पक्षनिर्णयवत् इति पिण्डात् प्रमाणं भवति लौहित्यमित्येतस्य सर्वस्य विमर्शः पिण्डार्थः रत्नाभरणं रत्नसंयुग अङ्गदादि योगी नित्यसमावेशयुक्तः सर्वशृङ्गारवेशाढ्यः अत्र योगिना अपि योगी अत्र योगी इत्यनेन ये जटा नख इत्यादि धारकः यद्वा कुण्डलादिधारण धारणं न विपरीतं नित्यसमावेशसंयुक्तः यश्रीचक्रस्थ एकनवति देवताः यस्य शरीरे नित्यं समाविष्टाः स भवति योगी आगमिकानां मते सर्वशृङ्गारवैशाढ्यः तत्र श्रीचक्रार्चनादिकाले तिलक अञ्जन मृगमद कस्तूरी इत्यादिभिः अत्युज्ज्वल अवयवविशेषाः सन् श्रीचक्रार्चनं कुर्यात् स्थिरमानसः अचञ्चलमनः कुङ्कुमार्धदेहस्थित्यारभ्य खेचिर्गाशक्तिचक्रत्तु नमस्व इति विसर्जयेत् इत्यन्तः रोगेषु विषमपदव्याख्या लिख्यते कर्पूरक्षोध इति कर्पूरचूर्णं विषमपद अप्रसिद्ध रक्तपुष्पावृत इति प्रथमार्थ अबहिर्मुख प्रथमार्थवम् कुण्डगोलोन्मिश्रितं गोरोचनाभावितं कुङ्कुमादिकं ये कुण्डगोलनिते तेषां संकेत एव भवति तत्र कुण्डगोलोन्मिश्रितं यद् वस्तुतः तत्ततीव अमेध्यं तत्र रक्तादि अस्य प्रसङ्गः नास्ति कुण्डगोलक इति नाम कश्चित् तत्त्वविशेषः तस्य संयुक्तेन गोरोचनेन भावितं कुङ्कुमादिपङ्कमिश्रितं भवति आर्तवम् ऋतुः तत्र ऋतुः आर्तवं ये तत् ये योषितादीनां ऋतोः अत्र अपि अत्र प्रसङ्गः नास्ति प्रथमार्तवं केषाञ्चित् मते भवति तस्य प्रथमार्तवं स्मरेत् प्रथमपुष्पिणी रुधिरबिन्दुनीलाकृतिं ये उच्छिष्टचाण्डालिनी दीव्याः ध्याने प्रथमार्तवम् इति तत्र पदमायात् कुङ्कुमारुणदेहस्तु इत्यारभ्य खेचर्याः शक्तिचक्रं तु क्षमस्व विसर्जयेत् इति अन्तेषु लोकेषु विषमपदव्याख्या लिख्यते अस्य टिप्पणम् अपि अतीव शोभनं वर्तते अरुणाधिकरणपूर्वपक्षनिर्णयवत् तत्र अरुणाधिकरणम् अरुणया पिङ्गाक्षा एका आयन्या सोमं क्रीणाति इति तु गौ विषये पूर्वमीमांसायां तृतीयाध्याये प्रथमपादे षष्ठम् अरुणाधिकार अरुणाधिकरणं तत्र अथारुणं ये आरुणम् एकः संस्कारः भवति उपनयने आरुणम् इत्यत्र अरुणया इति तृतीयया आरुण्यगुणयुक्तस्य त्रयसाधनत्वं प्रतीयते
न च अमूर्तस्य गुणस्य तत्सम्भवति अतो वाक्यस्य इह अविनियो विनियोजकत्वात् प्रकरणमेव विनियोजकं ग्राह्यम् ततश्च सोमप्रकरणे यानि ग्रहचमसादीनि द्रव्याणि सन्ति तानि सर्वाण्यपि परिच्छिद्य येन द्वारेण आरुण्यं साधनं भवति पूर्वपक्षन्यायः येन न्यायेन अत्रापि पूजायां मुक्तो रक्तवर्णः पूजासाधन सर्वपरिच्छेदकम् इति आयाति ये रामचन्द्र शर्मावादस्य सम्यक् समाधानं सम्यक् समाधातुं शक्नुवन्ति सहजः नाम प्रामाण्यम आचार्य भवन्तः यद् वदिष्यन्ति तदेव प्रमाणं प्रामाण्यम् करणम् अरुणोधिकरणे पूर्वविप्साय तृतीयाध्यायस्य प्रथमपादे अरुणाधिकरणं तत्र अरुणया पिङ्गाक्षा एकहायन्या सोमं क्रीणाति इति तैत्तिरीयसंहितायाम् इत्यत्र अरुणया इति तृतीयया आरुण्यगुणस्य क्रयसाधनत्वं प्रतीयते अरुणया तत्र आरुण्यगुणानां क्रयसाधनत्वं प्रतीयते अमूर्तस्य गुणस्य तद् न सम्भवति अतो वाक्यस्य इह अविनियोजकत्वात् प्रकरणमेव विनियोजकं ग्राह्यम् तत्र यत्र वाक्यस्य वाक्यस्य एव केवलस्य विनियोजकत्वं न भवति न सिद्ध्यति तत्र सम्पूर्णं प्रकरणमेव विनियोजकं मन्यते विनियोजकः मन्यते ततश्च सोमप्रकरणे यानि ग्रहचमसादीनि द्रव्याणि सन्ति तानि सर्वाणि परिच्छिद्य तेन द्वारेण आरुण्यं साधनं भवति इति पूर्वपक्षन्यायः तेन न्यायेन अत्रापि पूजायां मुक्तो रक्तवर्णः पूजा साधन सर्वद्रव्यपरिच्छेदक इति आयाति अतो रक्तवर्णतया उक्तानि अनुक्तानि च पूजाद्रव्याणि रक्तान्येव सम्पादनीयानि इह पूर्वपक्षन्यायोऽपि निर्णयहेतुतया अभ्युपीयते बाधकाभावात् तो तत्र इति यावत्तु जातं क्व निर्मेयम् इति कथं निर्मेयम् इत्यस्य अग्रे वर्णनं क्रियते भूप्रदेशे समे शुद्धे गोमयेनोपलेपिते पुष्पप्रकरणसङ्कीर्णे तत्र उक्तानामपि रक्तवर्णत्वम् अनुक्तानामपि रक्तवर्णत्वम् इति अनेन भङ्ग्या प्राप्यते पुष्पप्रकरणसङ्कीर्णे धूपामोदसुगन्धिते सिन्दूररजसा देवी कुङ्कुमेन अथवा पुनः आलिखेत् प्रथमं चक्रम् तत्र गोमयेन उपलिप्ते पुष्पप्रकरणसङ्कीर्णे धूपामोदसुगन्धिते तत्र वीद्यां पटले सिन्दूररजसा यद्वा कुङ्कुमेन प्रथमं चक्रम् आलिखेत् समशक्ति कोणशक्तिग्रम समाश्रमति सुन्दरम् अवैर्मुखः तत्र अत्र स्थैर्यं मनस्थैर्यं तु नितराम् उपेक्षते कथञ्चित् चपलः सर्वजन्तूनां देश्यो भवति भारत स्थिरासनः न पाणिपादज्वालः न नेत्रचपलो यदि न पाणिचपलः इति शिष्टस्य लक्षणं यः चपलः अर्थात् पाणिपायस्य पाणिपादादिषु चापल्यं भवति स सर्वेषां द्वेषः भवति कथं भवति यतो हि अशिष्टः पूजाचक्रविन्यासस्थलस्य गुणविधिं आह भूप्रदेश इति अत्र प्रदेशशब्दः स्थलवाची यथा भगवान् व्यासमुनिः स्थलः प्रदेशानां क्वचित् काश्मीरेषु कोङ्कणेषु वेङ्केषु इत्यादि तत्र वाक्यम् उपलभ्यते आगमादिषु तदत्र न सङ्गतम् प्रदेश इति पदेन यस्मिन् देशविशेषे श्रीचक्रस्य लेखनं क्रियते तावदेव प्रदेशीपदेन निर्दिश्यते प्रदेशेषु राष्ट्राणां कृतं युगमवर्तत इति समय निम्नोन्नतवर्जिते तत्र समतलं स्यात् यदा यत्र चक्रलेखनं क्रियते चक्रराजस्य तत्र क्वचित् उच्चावचत्वं खातखव्वरादीनि न सन्तु शुद्धे यदनार्हे चक्रराजविन्यासद्रव्यम् आह सिन्दूर चक्रराजस्य लेखनं सिन्दूरेण वा क्रियते सिन्दूरद्रव्ये किञ्चित् दाडिमी कुसुमोपमा दाडिमी पुष्पस्य भवति सिन्दूरसदृशम् एतद् ये भगवत् हनुमत् विग्रहादौ सिन्दूर भवति केचन गणपतियन्त्रेपि लाक्षासिन्दूरवर्णं भवति
तत्र सिन्दूरेण यद्वा कुङ्कुमेन, कुङ्कुमः भवति रक्तवर्णः, तो उभयोः मध्ये यत्किमपि उपलभ्यते तेनैव चक्रराजस्य विन्यासः लेपनादिकं करणीयम्। सर्वशृङ्गारवेषाढ्यः सर्वाङ्गमनुलुप्य, शृङ्गारो भाव रस स्थिति प्रेक्षणादिलक्षणः, वेषः स्त्रीरूपधारित्वं त्रिपुरीकृतविक्रम न्यासादिना देवी वपुर्भूत्वा, तो न देवः देवमर्चयतीति देवी रूपोऽहम् इत्थं कामकलात्मकम् आत्मानं कामकलात्मकम् अनिशं ध्यात्वा हृदयं तत्र प्रसादबीजं दिव्या हृदयत्वेन ध्यावत् अहर्निशं ध्यायेत इति लिखितम्। तत्पूजाकाले तु विशेषतया आत्मनः देवीरूपत्वं मन्यते। न्यासादिना देवी बभूवुर्भूत्वा इति भावः, स्थिरमानस इति चित्तैकाग्र्यं कृत्वा। यद्दुरक्तपुष्पावृत इत्यर्धविशेषणं तस्य प्राथमिककुण्डकोलोत्थपरतया साम्प्रदायिकैर्व्याख्यानात् न फौनरुक्तम्। अर्घ इति कुण्डकोलकाख्यो द्रव्यविशेषः। जयरथमते अर्घ इति कुण्डकोलक इति नामधेयः द्रव्यविशेषः। क्वचित्तु शक्तिसङ्गमात् इति आज्ञया आगतः वक्ष्यमाणः। तत् सभ्य अपसभ्य सभ्यापसभ्य इति स्वगुरुक्रमात् यादृशक्रमः आयाति तमनुसृत्य ये करणीयम्। पुरत्रयं ध्यात्वा सर्वविद्या करुषुद्धिं कारयेत्। आत्मानं चक्रासनं दद्यात्, आत्मासनं दद्यात् चक्रासनं स्वयं स्वात्मानं। पादयोः आत्मासनं, जानुनी चक्रासनं और जंघामूले सर्वमंत्रासनम और मूले साध्यसिद्धासनम। ध्यात्वा इत्यादिभिः चतुर्भिर्बीजयन्त्रान्वित सोमादित्रयात्मक चक्र ध्यान पूर्वकं संविधानमाह ध्यात्वेत्यनेन प्रायत्यार्थं प्राणनिग्रहोऽपि विवक्षितः। प्राणनिग्रह प्राणायामः। ततो रक्षां प्रकुर्वीद पूर्वोक्त कुलविद्यया। कुलविद्यया ऐं क्लीं सौः इत्यनेन रक्षा क्रियते। ऐं क्लीं सौः महातृसुन्दरी स्वात्मानं रक्ष रक्ष स्वाहा इति हृदयाञ्जलिं दत्त्वा आत्मरक्षा क्रियते इत्यस्मदादयः। षडङ्गन्यासयोगेन नमस्कारादियुक्तया शिरो ललाट भ्रूकण्ठ भ्रूमध्य कण्ठरन्नाभिगोचरे आधारे व्यूहदं यावन्यासमष्टभिः आचरे। दह्यन्ते ध्यायमानानां धातूनां यथामला तदेन्द्रियाणां दह्यन्ते दोषाः प्राणस्य प्राणनिग्रह प्राणायामः। सर्व आद्य विद्यया वाग्भवं प्रथमं। न्यस्यङ्गानि जाङ्गुलीषु करयोः स्थिताः इति भक्तनागेन उक्तरीत्या मध्यमादितालान्तिमं कर शुद्धिरुक्ता। ततो रक्षाम् इति तदा चतुष्टय कल्पनानन्तरं देहरक्षा पूर्वोक्तकुलविद्यया औ मध्यगतम् इति सूत्रो तया षडङ्गन्यासयोगेन हृदयशिरश्चिराध्वजेन नेत्रस्त्रयोगेन नमस्कारादि युक्तया हरियुतिवषडहोम औषधखण्डपदयुक्तया। पश्चादि आसनचतुष्टय कल्पनायानन्तरं भट्टनागोक्तिरीत्या मध्यमादि तालान्तिमं करशुद्धिरुक्ता। मध्यमं ऐं क्लीं सः ऐं क्लीं सः करदलगरुष्ट एवं भवति। न्यस्य अङ्गानि अङ्गुलीषु करयोस्ते करशुद्धिरुक्तम्। तत्र अमां सह एव रक्षा आचनतुष्टय कल्पनानन्तरं और देहादिरक्षा आसनचतुष्टय कल्पनानन्तरं
ऐं क्लीं स्वाहा इत्यनेन ऐं क्लीं स्वाहा महासुन्दरी स्वात्मानं रक्ष रक्ष स्वाहा इति मन्त्रेण देयरक्षात् एयौ मध्यगतम् इत्युक्त्या षडङ्गन्यासयोगेन हृदयस्य रक्षिका कवचेन अस्त्रयोगेन नमस्कारादीप्तया नतिः हुम् अर्थात् नमः ओं षड् हुं षड् फट् इत्यादिक्त्या हृदयशिरशिका कवचनेत्र अस्त्र इत्यादीनां न्यासः क्रियते ऐं हृदयाय नमः ह्रीं हृदये स्वाहा क्लीं शिवाय वषट् ऐं कवचाय हुं क्लीं नेत्रत्रयाय वषट् साहो अस्त्राय फट् इति अग्रे अस्य ईदृशं स्वयमेव ऊहनीयम् ततः पद्मनिभां देवीं देव्या ध्यानं पद्मनिभां देवीं बालार्ककिरणारुणां जपाकुसुमसङ्काशां दाडिमी कुसुमोपमा पद्मरागप्रतीकाशां कुङ्कुमामोदसन्निभां पद्मरागसमाभां स्फुरन्मुकुटमणिक्य किङ्किणीजालमण्डितां कालालिकुलसङ्काश कुटिलालकपल्लवा अलकः केशपाशाः काल कृष्णवर्ण अरिकुलः भ्रमराणां समूहसदृशं भगवत्याः कुटिलालक अलकः नाम केशपाशाः प्रत्यग्रारुणसङ्काश वदनां भोजमण्डलां किञ्चिदर्धेन्दुललित कुटिलललाटां मृदुपट्टिका पिनाकी धनुराकार सुध्रुवं परमेश्वरीम् आनन्दमदितोल्लोल लीलान्दोलितलोचनां सुरनमयूगसङ्घात विततस्वर्णकुण्डलां सुगण्डमण्डला भौगज्जितेन्दुमृदुमण्डलां विश्वकर्मादिन्द्रमाण सूत्र सुस्पष्टनासिकां ताम्रविद्रुमबिम्बावर रक्तोष्टीमृतोपमां स्मिर्माधुर्यविजित माधुर्या रससागराम् अनौपम्यगुणोपेत चिबुकोत्तीर्णोपितां कम्बुग्रीवां विशालाक्षीं मृणाललितैर्भुजैः रक्तोत्पलदलाकार कुसुमाकराम्बुजां कराम्बुजनखज्जोत्स्ना वनिता नभस्थलां वितानितनभस्थलां कराम्बुजनखज्जोत्स्ना वितानितनभस्थलां मुक्ताहारलतोपेत समुन्नतपयोधरां त्रिवली मलनायुक्त मध्यदेशसुशोभितां लावण्यसरितावर्तकारणाभिविभूषिताम् अनर्घ्यरत्नखचिता काञ्चीयुक्तनितम्बिनीं दिरद रोमराजिवराङ्कुशां कदलीललितस्तम्भ कुसुमा कुसुमा रोरुमीश्वरी लावण्यकदली तुल्यजङ्घायुवलमण्डितां नवदब्रह्मशिरोरत्ननिकृष्टचरणाम्बुजां शीतांशु सतसङ्काश कान्तिसन्तानहासिनीं लौहित्यजितसिन्दूर जपा दाडिमरागिणीं रक्तवस्त्रपरिधानां पाशाङ्कुशकरोद्यतां रक्तपुष्पनिविष्टां तु रक्ताभरणमण्डिता चतुर्भुजां त्रिनेत्रां तु पञ्चबाणधनुर्धरां कर्पूरशकुलोनमिश्रत्ताम्बूला पूरिताननां गूढदुर्भपदद्वन्द्वां प्रपदाजितकच्छपां तनुदीर्घाङ्गुली भास्वन्नखचन्द्रविराजितां महामृगमदोद्दामं अङ्कुशा कुङ्कुमारुणविग्रहां सर्वशृङ्गारवैशाट्यां सर्वालङ्कारभूषितां जगदाह्लादजननीं जगदरञ्जनकारिणीं जगदाकर्षणकरीं जगदकारणरूपिणीं सर्वमन्त्रमयीं देवीं सर्वसौभाग्यसुन्दरीं सर्वलक्ष्मीमयीं नित्यां परमानन्दनन्दितां महात्रिपुरमुद्रां तु स्मृत्वा वाहन रूपे महात्रिपुरमुद्रा केषाञ्चित् पते सर्वखण्डा एव महात्रिपुरमुद्रा इति पदेन निर्दिष्टा महात्रिपुरमुद्रा देव्या वाहनवेलायां मन्तर्यागानन्तरं मुद्रा नवकम् आधारादि ब्रह्मरन्ध्रान्त नवाधारेषु परशक्तिविक्रम तत्र मुद्रा नवक इति यतोहि त्रिखण्डा मुद्रा गृहीत त्रिखण्डा मुद्रायां तस्याभ्यन्तरे पुष्पं न्यस्य तस्मिन् देव्याः नासापुटेन निस्सार्य तस्मिन् देवीम् आवाह्य पुनः यन्त्रविग्रहात् देव्याः आवाहनं तो अस्य ध्यानस्य विवेचनं और देव्या आवाहनादि मुद्राणां विचारः श्वः भविष्यति। ओम नमो हम पदार्थाय लोकानां सिद्धे हेतवे सच्चिदानंदरूपाय शिवाय परमात्मने ओम नमः शिवाय सकतं पंचगत्तिविधायिने चिदानंद घनस्वात्म परमार्थावभास नारायण नम्यन्ते तामिति